जय श्रीमन्नारायण। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं नवमः स्कन्धः अथ प्रथमोऽध्यायः। राजोवाच मन्वन्तराणि सर्वाणि त्वयोक्तानि श्रुतानि मे वीर्याणि अनन्तवीर्यस्य हरेस्तत्र कृतानि च। मन्वन्तराणि सर्वाणि त्वयोक्तानि श्रुतानि मे वीर्याणि अनन्तवीर्यस्य हरेस्तत्र कृतानि च। योऽसौ सत्यव्रतो नाम राजर्षिर्द्रविडेश्वरः ज्ञानं योतीतकल्पान्ते लेभे पुरुषसेवया स वै विवस्वतः पुत्रो मनुरासीत् इति श्रुतम्। त्वत्तस्तस्य सुताश्चोक्ता इक्ष्वाकुप्रमुखा नृपाः तेषां वंशं पृथग् ब्रह्मन् वंस्यानुचरितानि च कीर्तयस्व महाभाग नित्यं शुश्रूषतां हिनः। ये भूता ये भविष्याश्च भवन्त्यद्यतनाश्च ये तेषां नः पुण्यकीर्तीनां सर्वेषां वद विक्रमान्। सूत उवाच एवं परीक्षिता राज्ञा सदसि ब्रह्मवादिनां पृष्टः प्रोवाच भगवान् शुकः परमधर्मवित्। श्रीशुक उवाच श्रूयतां मानवो वंशः प्राचुर्येण परन्तप न शक्यते विस्तरतो वक्तुं वर्षशतैरपि। परावरेषां भूतानाम् आत्मा यः पुरुषः परः स एवासीत् इदं विश्वं कल्पान्तेऽन्यन्न किञ्चन। तस्य नाभेः समभवत् पद्मकोशो हिरण्मयः तस्मिन् यज्ञे महाराज स्वयंभूश्चतुराननः। मरीचिर्मनसस्तस्य यज्ञे तस्यापि कश्यपः दाक्षायण्यां ततोदित्यां विवस्वान् अभवत् सुतः। ततो मनुश्राद्धदेवः संज्ञायामास भारत श्रद्धायां जनयामास दशपुत्रान् स आत्मवान्। इक्ष्वाकुनृगशर्याति दिष्टधृष्टकरूषकान् नरिष्यन्तं पृषध्रं च नभगं च कविं विभुः। अप्रजस्य मनोः पूर्वं वसिष्ठो भगवान् किल मित्रावरुणयोरिष्टिं प्रजार्थम् अकरोत् प्रभुः। तत्र श्रद्धा मनोः पत्नी होतारं समयाचत द्वैत्रर्थमुपागम्य प्रणिपत्य पयोव्रता। प्रेषितोध्वर्युणा होता ध्यायंस्तत्सु समाहितः हविषि व्यचरत्तेन वषट्कारं गृणन् द्विजः। होतुस्तद्व्यभिचारेण कन्येला नाम सा भवत् तां विलोक्य मनुः प्राह नातिरिष्टमना गुरुं। भगवन् किमिदं जातं कर्मं वो ब्रह्मवादिनां विपर्ययम् अहो कष्टं मयैवं स्याद् ब्रह्मविक्रिया। यूयं मन्त्रविदो युक्तास्तपसा दग्धकिल्बिषाः कुतः सङ्कल्पवैषम्यम् अनृतं विबुधेष्विव। तन्निशम्य वचस्तस्य भगवान् प्रपितामहः होतुर्व्यतिक्रमं ज्ञात्वा बभाषेरभिनन्दनम्। एतत्सङ्कल्पवैषम्यं होतुस्ते व्यभिचारतः तथापि साधयिष्येते सुप्रजास्त्वं स्वतेजसा। एवं व्यवसितो राजन् भगवान् समहायसाः अस्तौषीद् आदिपुरुषम् इलायाः पुंस्त्वकाम्यया। तस्मै कामवरं तुष्टो भगवान् हरिरीश्वरः ददाविलाभवत्तेन सुद्युम्नः पुरुषर्षभः। स एकदा महाराज विचरन् मृगयां वने वृतः कतिपयामात्यैरश्वमारुह्य सैन्धवम् प्रगृह्य रुचिरं चापं सरांश्च परमाद्भुतान् दंशितोऽनुमृगं वीरो जगाम दिशमुत्तरां। सकुमारो वनं मेरोरधस्तात् प्रविवेशः यत्रास्ते भगवान् सर्वो रममाणः सहो मया। तस्मिन् प्रविष्ट एवासौ सुद्युम्नः परवीरः अपश्यत् स्त्रियमात्मानम् अश्वं च वडवां नृप। तथा तदनुगाः सर्वे आत्मलिङ्गविपर्ययं दृष्ट्वा विमनसो भूवन् वीक्ष्यमाणाः परस्परं। राजोवाच कथमेवं गुणोदेशः केन वा भगवन् कृतः प्रश्नमेनं समाचक्ष्व परं कौतूहलं हिनः। श्रीशुक उवाच एकदा गिरिशं द्रष्टुं ऋषयस्तत्र सुव्रताः दिशो वितिमिराभासाः कुर्वन्तः समुपागमन्। तान् विलोक्याम्बिका देवी विवासा व्रीडिता भृशं भर्तुरङ्कात् समुत्थाय नीवीम् आस्वथ पर्यधात्। ऋषयोऽपि तयोर्वीक्ष्य प्रसङ्गं रममाणयोः
निवृत्ताः प्रयुस्तस्मान्नरनारायणाश्रमं तदिदं भगवान् आह प्रियायाः प्रियकाम्यया स्थानं यः प्रविशेद् एतद् स वै योषित् भवेदिति तत ऊर्ध्वं वनं तद् वै पुरुषा वर्जयन्ति सा चानुचरसंयुक्ता विचचार वनाद् वनम् अथ तामाश्रमाभ्यासे चरन्तीं प्रमदोत्तमां स्त्रीभिः परिवृतां वीक्ष्य चकमे भगवान् बुधः सापितं चकमे शुभ्रुः सोमराजसुतं पतिं स तस्यां जनयामास पुरूरवसमात्मजम् एवं स्त्रीत्वमनुप्राप्तः सुद्युम्नो मानवो नृपः सस्मारस्वकुलाचार्यं वसिष्ठमिति शुश्रुमा स तस्य तां दशां दृष्ट्वा कृपया वृषपीडितः सुद्युम्नस्याशयनपुंस्त्वम् उपाधावत शङ्करं तुष्टस्तस्मै स भगवान् ऋषये प्रियमावहन् स्वां च वाचमृतां कुर्वन् इदमाह विशाम्पते मासं पुमान् स भविता मासं स्त्री तव गोत्रजः इत्थं व्यवस्थया कामं सुद्युम्नोऽवतु मेदिनीम् आचार्यानुग्रहात् कामं लब्ध्वा पुंस्त्वं व्यवस्थया पालयामास जगतिं नाभ्यनन्दन् स्मतं प्रजाः तस्योत्कलो गयो राजन् विमलश्च सुतास्त्रयः दक्षिणापथराजानो बभूवुर्धर्मवत्सलाः ततः परिणते काले प्रतिष्ठानपतिः प्रभुः पुरूरवस उत्सृज्य गां पुत्राय गतो वनम् हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे इलोपाख्याने प्रथमोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं गते सुद्युम्ने मनुर्वैवस्वतः सुते पुत्रकामस्तपस्तेपे यमुनायां शतं समाः ततो यजन्मनुर्देवम् अपत्यार्थं हरिं प्रभुम् इक्ष्वाकुपूर्वजान् पुत्रान् लेभे स्वसदृशान् दश। पृषद्रस्तु मनोः पुत्रो गोपालो गुरुणा कृतः पालयामास गायत्तो रात्र्यां वीरासनव्रतः। एकदा प्राविशद्गोष्ठं शार्दूलो निशिवर्षति शयाना गाव उत्थाय भीतास्ता बभ्रमुर्व्रजे। एकां जग्राह बलवान् सा चुक्रोशभयातुरा तस्यास्तत्क्रन्दितं श्रुत्वा पृषद्रो विशसारः खड्गमादाय तरसा प्रलीनो डुगणे निशि। अजानन् अहनद् बभ्रो शिरः शार्दूलशङ्कया व्याघ्रोऽपि वृक्णश्रवणो निस्त्रिंसाग्राहतस्ततः निश्चक्रामवृषं भीतो रक्तं पथि समुत्सृजन् मन्यमानो हतं व्याघ्रं पृषद्रः परवीरः। अद्राक्षित् स्वहतां बभ्रुं व्युष्टायां निशि दुःखितः तं सशापकुलाचार्यः कृतागसमकामतः नक्षत्रबन्धुः शूद्रत्वं कर्मणा भविता मुना। एवं सप्तस्तु गुरुणा प्रत्यगृह्णात् कृताञ्जलिः अधारयद्व्रतं वीर ऊर्ध्वरेता मुनिप्रियं वासुदेवे भगवति सर्वात्मनि परे मले। एकान्तित्वं गतो भक्त्या सर्वभूतसुहृत्समः विमुक्तसङ्गः शान्तात्मा संयताक्षो परिग्रहः यदृच्छयोपपन्नेन कल्पयन् वृत्तिमात्मनः आत्मन्यात्मानमाधाय ज्ञानतृप्तः समाहितः विचचारमहीमेतां जडान्धबधिराकृतिः। एवं वृत्तो वनं गत्वा दृष्ट्वा दावाग्निमुत्थितं
तेनोपयुक्तकरणो ब्रह्म प्राप परं मुनिः। कविः कनीयान् विषयेषु निःस्पृहो विसृज्य राज्यं सह बन्धुभिर्वनं। निवेश्य चित्ते पुरुषं स्वरोचिषं विवेश कैशोरवयाः परङ्गतः। करुषान् मानवादासन् कारुषाः क्षत्रजातयः उत्तरापथगोप्तारो ब्रह्मण्या धर्मवत्सलाः। धृष्टाद्धाष्टमभूत् क्षत्रं ब्रह्मभूयं गतं क्षितौ मृगस्य वंशः सुमतिर्भूतज्योतिस्ततो वसुः। वसोः प्रतीकस्तत्पुत्र ओगवानोगवत्पिता कन्या चौगवती नाम सुदर्शन उवाहतां। चित्रसेनो नरिष्यन्तादृक्षस्तस्य सुतोऽभवत् तस्य मीढ्वांस्ततः कूर्च इन्द्रसेनस्तु तत्सुतः। वीतिहोत्रस्त्विन्द्रसेनात् तस्य सत्यस्रवा अभूत् उरुस्रवाः देवदत्तस्ततोऽभवत्। ततोऽग्निवेश्यो भगवान् अग्निः स्वयमभूत् सुतः। कानीन इति विख्यातो जातु कर्ण्यो महान् ऋषिः। ततो ब्रह्मकुलं जातम् आग्निवेश्यायनं नृप। नरिष्यन्तान्वयः प्रोक्तो दिष्टवं समतः शृणु। नाभागो दिष्टपुत्रोऽन्यः कर्मणा वैश्यतां गतः। भलन्दनः सुतस्तस्य वत्सप्रीतिर्भलन्दनात्। वत्सप्रीते सुतः प्रांशुस्तत्सुतं प्रमतिं विदुः। खनित्रः प्रमतेस्तस्मात् चाक्षुषोऽथ विविंशतिः। विविंशतिसुतोरम्भः खनिनेत्रोऽस्य धार्मिकः। करन्धमो महाराज तस्यासीद् आत्मजो नृप। तस्यावीक्षितसुतो यस्य मरुत्तश्चक्रवर्त्यभूत्। संवर्तो याजयदियं वै महायोग्यं गिरः सुतः। मरुत्तस्य यथा यज्ञो न तथान्यस्य कश्चन। सर्वं हिरण्मयं त्वासीत् यत्किञ्चिच्चास्य शोभनम्। अमाद्यदिन्द्रः सोमेन दक्षिणाभिर्द्विजातयः। मरुतः परिवेष्टारो विश्वे देवाः सभासदः। मरुत्तस्य दमः पुत्रस्तस्यासीद् राज्यवर्धनः। सुधृतिस्तत्सुतो यज्ञे सौधृतेयो नरः सुतः। तत्सुतः केवलस्तस्मात् बन्धुमान् वेगवान् ततः। बन्धुस्तस्याभवद् यस्य तृणबिन्दुर्महीपतिः। तं भेजे लम्बुसा देवी भजनीयगुणालयं। वराप्सरा यतः पुत्रः कन्या चेटबिडाभवत्। तस्याम् उत्पादयामास विश्रवाधनदं सुतं। प्रादाय विद्यां परमां ऋषिर्योगेश्वरात् पितुः। विशालः शून्यबन्धुश्च धूम्रकेतुश्च तत्सुताः। विशालो वंशकृतराजा वैशालीं निर्ममे पुरीम्। हेमचन्द्रः सुतस्तस्य धूम्राक्षस्तस्य चात्मजः। तत्पुत्रात् संयमादासीत् कृशाश्वः सह देवजः। कृशाश्वात् सोमदत्तो भूद्युष्वमेधैरिडस्पतिम्। इष्ट्वा पुरुषमापाग्र्यां गतिं योगेश्वराश्रितः। सोमदत्तिस्तु सुमतिस्तत्सुतो जनमेजयः। एते वैशालभूपालास्तृणबिन्दोर्यशोधराः। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे द्वितीयोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्री कृष्ण गोविंद हरे मुरारे। हे नाथ नारायण वासुदेव। ओं नमो भगवते वासुदेवाय। अथ तृतीयोऽध्यायः। श्रीशुक उवाच। शर्यातिर्मानवो राजा ब्रह्मिष्ठः स बभूवः। यो वा अंगिरसां सत्रे द्वितीयमह ऊचिवान्। सुकन्या नाम तस्यासीत् कन्या कमललोचना।
तया सार्धं वनगतो यगमत्यवनाश्रमं सा सखीभिः परिवृता विचिन्वत्यङ्घ्रिपान् वने वल्मीकरन्ध्रे ददृशे खद्योते इव ज्योतिषी ते दैव चोदिता बाला ज्योतिषी कण्टकेन वै अविध्यन्मुग्धभावेन शुश्रावासृक्ततो बहु सकृन्मूत्रनिरोधो भूत्सैनिकानां च तत्क्षणात् राजर्षिस्तमुपालक्ष्य पुरुषान् विस्मितो ब्रवीत् अप्यभद्रं न युष्माभिर्भार्गवस्य विचेष्टितं व्यक्तं केनापि नस्तस्य कृतमाश्रमदूषणं सुकन्या प्राह पितरं भीता किञ्चित् कृतं मया द्वे ज्योतिषी अजानन्त्या निर्भिन्ने कण्टकेन वै दुहितुस्तद्वचः श्रुत्वा शर्यातिर्जातसाध्वसः मुनिं प्रसादयामास वल्मीकान्तर्हितं शनैः तदभिप्रायमाज्ञाय प्रादाद्वितरं मुनेः कृच्छ्रान्मुक्तस्तमामन्त्र्य पुरं प्रायात् समाहितः सुकन्याच्यवनं प्राप्य पतिं परमकोपनं प्रीणयामास चित्तज्ञा अप्रमत्तानुवृत्तिभिः कस्यचित्त्वथ कालस्य नासत्यावाश्रमागतौ तौ पूजयित्वा प्रोवाच वयो मे दत्तमीश्वरौ ग्रहं ग्रहीष्ये सोमस्य यज्ञे वामप्यसोमपोः क्रियतां मे वयोरूपं प्रमदानां यदीप्सितं बाडमित्युचतुर्विप्रम् अभिनन्द्यभिषक्तमौ निमज्जतां भवानस्मिन् हृदे सिद्धविनिर्मिते इत्युक्त्वा जरयाग्रस्तदेहो धमनिसन्ततः हृदं प्रवेशितोऽस्विभ्यां बलीपलितविप्रियः पुरुषास्त्रयोत्तस्थुरपीत्य वनिता प्रियाः पद्मस्रजः कुण्डलिनस्तुल्यरूपाः सुवाससः तान् निरीक्ष्य वरारोहा स्वरूपान् सूर्यवर्चसः अजानती पतिं साध्वी अश्विनौ शरणं ययौ दर्शयित्वा पतिं तस्यै पातिव्रत्येन तोषितौ ऋषिमामन्त्रे ययतुर्विमानेन त्रिविष्टभं यक्षमाणोऽथ शर्यातिश्च्यवनस्याश्रमं गतः ददर्श द्वितुः पार्श्वे पुरुषं सूर्यवर्चसं राजा द्वितरं प्राह कृतपादाभिवन्दनाम् आशिषश्चाप्रयुञ्जानो नातिप्रीतमना इव चिकीर्षितं ते किमिदं पतिस्त्वया प्रलम्बितो लोकनमस्कृतो मुनिः यत्त्वं जराग्रस्तमसत्यसम्मतं विहाय जारं भजसे मुमध्वगम् कथं मतिस्ते वगतान्यथा सतां कुलप्रसूते कुलदूषणं त्विदं बिभर्षि जारं यदपत्रपाकुलं पितुश्च भर्तुश्च न यस्य धस्तमः एवं ब्रुवाणं पितरं स्मयमाना शुचिस्मिता उवाच तात जामाता तवैष भृगुनन्दनः शशंस पित्रे तत्सर्वं वयोरूपाभिलम्बनं विस्मितः परमप्रीतस्तनयां परिसस्वजे सोमेन याजयन् वीरं ग्रहं सोमस्य चाग्रहीत् असोमपोरप्यश्विनोश्च्यवनस्वेन तेजसा हन्तुं तमाददे वज्रं सद्यो मन्युरमर्षितः स वज्रं स्तम्भयामास भुजमिन्द्रस्य भार्गवः अन्वजानंस्ततः सर्वे ग्रहं सोमस्य चाश्विनोः विषजाविति यत्पूर्वं सोमाहुत्या बहिष्कृतौ उत्तानबर्हिरानर्तो भूरिषेण इति त्रयः शर्यातेरभवन् पुत्रा आनर्तात् रेवतोऽभवत् सोऽन्तः समुद्रे नगरीं विनिर्माय कुशस्थलीम् आस्थितो भुङ्क्तविषयान् आनर्तादीन् अरिन्दम तस्य पुत्रशतं जज्ञे ककुद्मी ज्येष्ठमुत्तमं ककुद्मी रेवतीं कन्यां स्वामादाय विभुं गतः कन्यापरं परिप्रष्टुं ब्रह्मलोकमपावृतम् आवर्तमाने गान्धर्वे स्थितो लब्धक्षणक्षणं तदन्ताद्यमानम्य स्वाभिप्रायं न्यवेदयत् तच्छ्रुत्वा भगवान् ब्रह्मा प्रहस्य तमुवाचः अहो राजन्निरुद्धास्ते कालेन हृदये कृताः तत्पुत्रपौत्रनप्त्रीणां गोत्राणि च न शृण्महे कालोऽभियातस्तृणव चतुर्युगविकल्पितः तद्गच्छ देवदेवांसो बलदेवो महाबलः कन्यारत्नमिदं राजन्नररत्नाय देहि भोः भुवो भारावताराय भगवान् भूतभावनः अवतीर्णो निजांसेन पुण्यश्रवणकीर्तनः इत्यादिष्टोऽभिवन्द्याजं नृपस्वपुरमागतः त्यक्तं पुण्यजनत्रासाद् भ्रातृभिर्दिक्ष्वस्थितैः सुतां दत्त्वा नवद्याङ्गीं बलाय बलशालिने बदर्याख्यं गतो राजा तप्तुं नारायणाश्रमं
हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे तृतीयोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ॐ नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण, गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। ॐ नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः। श्रीशुक उवाच। नाभागो नवगापत्यं यं ततं भ्रातरः कविं, यविष्ठं व्यवजन्दायं ब्रह्मचारिणमागतं। भ्रातरो भाङ्क्त किं मह्यं भजाम पितरं तव, त्वां ममार्यास्तथा भाङ्क्षुर्मा पुत्रकतदादृथाः। इमे अङ्गिरसः सत्रम् आसतेद्य सुमेधसः, षष्ठं षष्ठमुपेत्याह कवे मुह्यन्ति कर्मणि। तां स्त्वं संशयसूक्ते द्वे वैश्वदेवे महात्मनः, ते स्वर्यन्तो धनं सत्र परिशेषितमात्मनः। दास्यन्ति ते तान् गच्छ तथा सकृतवान् यथा, तस्मै दत्त्वा ययुः स्वर्गं ते सत्र परिशेषितं। तं कश्चित् स्वीकरिष्यन्तं पुरुषः कृष्णदर्शनः, उवाचोत्तरतो भेत्य ममेदं वास्तुकं वसु। ममेदं ऋषिभिर्दत्तम् इति तर्हि स्म मानवः, स्यान्नौ ते पितरि प्रश्नः पृष्टवान् पितरं तथा। यज्ञवास्तुगतं सर्वम् उच्छिष्टं ऋषयः क्वचित्, चक्रुर्विभागं रुद्राय सदेवः सर्वमर्हति। नाभागस्तं प्रणम्याह तवेश किल वास्तुकम्, इत्याह मे पिता ब्रह्मन् शिरसा त्वां प्रसादये। यत्ते पिता वदद्धर्मं त्वं च सत्यं प्रभाससे, ददामि ते मन्त्रदृशे ज्ञानं ब्रह्म सनातनं। गृहाण द्रविणं दत्तं मत्सत्रे परिशेषितम्, इत्युक्त्वान्तर्हितो रुद्रो भगवान् सत्यवत्सलः। य एतत् संस्मरेत् प्रातः सायं च सुसमाहितः, कविर्भवति मन्त्रज्ञो गतिं चैव तथात्मनः। नाभागाद् अम्बरीशो भून् महाभागवतः कृति, नास्पृशत् ब्रह्मशापोऽपि यं न प्रतिहतः क्वचित्। राजोवाच। भगवन् श्रोतुमिच्छामि राजर्षेस्तस्य धीमतः, न प्राभूत् यत्र निर्मुक्तो ब्रह्मदण्डो दुरत्ययः। श्रीशुक उवाच। अम्बरीशो महाभागः सप्तद्वीपवतीं महीम्, अव्ययां च श्रियं लब्ध्वा विभवं चातुलं भुवि। मेनेति दुर्लभं पुंसां सर्वं तत् स्वप्नसंस्तुतं, विद्वान् विभवनिर्वाणं तमो विशति यत् पुमान्। वासुदेवे भगवति तद्भक्तेषु च साधुषु, प्राप्तो भावं परं विश्वं येनेदं लोष्टवत् स्मृतम्। स वै मनः कृष्णपदारविन्दयोर्वचांसि वैकुण्ठगुणानुवर्णने, करौ हरेर्मन्दिरमार्जनादिषु श्रुतिं चकाराच्युतसत्कथोदये। मुकुन्दलिङ्गालयदर्शने दृशौ तद्भृत्य गात्रस्पर्शेऽङ्गसङ्गमम्, घ्राणं च तत्पादसरोजसौरभे श्रीमत्तुलस्या रसनां तदर्पिते। पादौ हरेः क्षेत्रपदानुसर्पणे, शिरो ऋषिकेशपदाभिवन्दने। कामं च दास्येन तु कामकाम्यया, यथोत्तमश्लोकजनाश्रया रतिः। एवं सदा कर्मकलापमात्मनः परेधि यज्ञे भगवत्यधोक्ष्यजे। सर्वात्मभावं विदधन् महीमिमां तन्निष्ठविप्राभीतः ससासः। ईजे स्वमेधैरधियज्ञमीश्वरं महाविभूत्योपचिताङ्गदक्षिणैः,
ततैर्वसिष्ठाचितगौतमादिभिर्धन्वन्यभिश्रोतमसौ सरस्वतीम् यस्य क्रतुषु गीर्वाणैः सदस्या ऋत्विजो जनाः तुल्यरूपाश्चानिमिषा व्यदृश्यन्त सुवाससः स्वर्गो न प्रार्थितो यस्य मनुजैरमरप्रियः शृण्वद्भिरुपगायद्भिरुत्तमश्लोकचेष्टितं समर्थयन्ति तान् कामाः स्वराज्यपरिभाविताः दुर्लभा नापि सिद्धानां मुकुन्दं हृदि पश्यतः स इत्थं भक्तियोगेन तपोयुक्तेन पार्थिवः स्वधर्मेण हरिं प्रीणन् सङ्गान् सर्वान् च निर्जहौ गृहेषु दारेषु सुतेषु बन्धुषु द्विपोत्तमस्यन्दनबाजिपत्तिषु अक्षय्यरत्नाभरणायुधादिषु अनन्तकोशेष्वकरोदसन्मतिम् तस्मादाधरिश्चक्रं प्रत्यनीकभयावहम् एकान्तभक्तिभावेन प्रीतो भृत्याभिरक्षणम् आरिराधैषु कृष्णं महिष्यातुल्यशीलया युक्तः संवत्सरं वीरो दधार द्वादशी व्रतं व्रतान्ते कार्तिके मासे त्रिरात्रं समुपोषितः स्नातः कदाचित् कालिन्द्यां हरिं मधुबनेर्चयत् महाभिषेकविधिना सर्वोपस्करसम्पदा अभिषिच्याम्बरा कल्पैर्गन्धमाल्यार्हणादिभिः तद्गतान्तरभावेन पूजयामास केशवं ब्राह्मणांश्च महाभागान् सिद्धार्थान् अपि भक्तितः गवां रुक्मविषाणीनां रूप्याङ्घ्रीणां सुवाससां पयःशीलवयोरूपवत्सोपस्करसम्पदां प्राहिणोत्सादुविप्रेभ्यो गृहेषु न्यर्बुदानि षट् भोजयित्वा द्विजानग्रे स्वाद्वन्नं गुणवत्तमं लब्धकामैरनुज्ञातः पारणायोपचक्रमे तस्य तर्ह्यतिथिः साक्षात् दुर्वासा भगवानभूत् तमानर्चातिथिं भूपः प्रत्युत्थानासनार्हणैः ययाचे व्यवहाराय पादमूलमुपागतः प्रतिनन्द्य सतद्याच्यां कर्तुमावश्यकं गतः निममज्जव्रियध्यायन् कालिन्दी सलिले शुभे मुहूर्तार्धावशिष्टायां द्वादश्यां पारणं प्रति चिन्तयामास धर्मज्ञो द्विजैस्तद्धर्मसङ्कटे ब्राह्मणातिक्रमे दोषो द्वादश्यां यदपारणे यत्कृत्वा साधु मे भूयात् अधर्मो वा न मां स्पृशेत् अम्बसा केवलेनाथ करिष्ये व्रतपारणं प्राहुरभक्षणं विप्राह्यसितं नासितं च तत् इत्यपः प्रास्य राजर्षिश्चिन्तयन् मनसाच्युतं प्रत्यचष्टकुरु श्रेष्ठ द्विजागमनमेव सः दुर्वासा यमुनाकूलात् कृतावश्यका आगतः राज्ञाभिनन्दितस्तस्य बुबुधे चेष्टितं धिया मन्युना प्रचलद्गात्रो भ्रुकुटिकुटिलाननः बुभुक्षितश्च सुतरां कृताञ्जलिमभाषत अहो अस्य नृशंसस्य श्रियोन्मत्तस्य पश्यत धर्मव्यतिक्रमं विष्णोरभक्तस्ये समानिनः यो माम् अतिथिमायातम् आतिथ्येन निमन्त्र्य च अदत्वा भुक्तवांस्तस्य सद्यस्ते दर्शये फलम् एवं ब्रुवाण उत्कृत्य जटां रोषविदीपितः तया स निर्ममे तस्मै कृत्यां कालानलोपमां तामापतन्तीं ज्वलतीम् असिहस्तां पदा भुवं वेपयन्तीं समुद्वीक्ष्य न चचालपदान् नृपः प्राग्दिष्टं भृत्यरक्षायां पुरुषेण महात्मना ददाह कृत्यां तां चक्रं क्रुद्धा हिमिव पावकः तदभिद्रवद् उद्वीक्ष्य स्वप्रयासं च निष्फलं दुर्वासा दुद्रुवे भीतो दिक्षु प्राणपरीप्सया तमन्वधावद् भगवद्रथाङ्गं दावाग्निरुद्धूतशिखो यथाहिं तथानुसक्तं मुनिरीक्षमाणो गुहां विभिक्षु प्रससारमेरोः दिशो नवक्ष्मां विवरान् समुद्रान् लोकान् सपालां स्त्रिदिवं गतः सः यतो यतो धावति तत्र तत्र सुदर्शनं दुष्प्रसहं ददर्श अलब्धनाथः स यदा कुतश्चित् सन्त्रस्तचित्तो रणमेषमाणः देवं विरिञ्चं समगाद्विधातस्त्राह्यात्मयोने जिततेजसो मां ब्रह्मोवाच स्थानं मदीयं सह विश्वमेतत् क्रीडावसाने द्विपरार्धसङ्गे भ्रूभङ्गमात्रेण हि सन्दिधक्षो कालात्मनो यस्य तिरो भविष्यति अहं भवो दक्षभृगुप्रधानाः प्रजेशभूतेश सुरेशमुख्याः सर्वे वयं यन्नियमं प्रपन्ना मूर्ध्न्यर्पितं लोकहितं वहामः प्रत्याख्यातो विरिञ्चेन विष्णुचक्रोपतापितः
दुर्वासाः शरणं यातः सर्वं कैलासवासिनं। श्रीरुद्र उवाच वयं न तात प्रभवाम भूम्नि यस्मिन् परेण्येऽप्यजजीवकोशाः भवन्ति काले न भवन्ति हीदृशाः सहस्रशो यत्र वयं भ्रमामः। अहं सनत्कुमारश्च नारदो भगवान् अजः कपिलोपान्तरतमो देवलो धर्म आसुरिः मरीचिप्रमुखाश्चान्ये सिद्धेशाः पारदर्शनाः विदाम न वयं सर्वे यन्मायां माययावृताः तस्य विश्वेश्वरस्येदं शस्त्रं दुर्विषहं हिनः तमेव शरणं याहि हरिस्ते संविधास्यति। ततो निराशो दुर्वासाः पदं भगवतो ययौ वैकुण्ठाख्यं यदध्यास्ते श्रीनिवासश्रिया सह सन्दैह्यमानोजितशस्त्रबह्निना तत्पादमूले पतितः स बेपथुः आहाच्युतानन्तसदीप्सितप्रभो कृतागसम्मावहि विश्वभावना अजानता ते परमानुभावं कृतं मयाघं भवतः प्रियाणां विधेहि तस्यापचितिं विधातरमुच्येत यन्नाम्न्युदितेनारकोऽपि। श्रीभगवानुवाच अहं भक्तपराधीनो यस्वतन्त्रैव द्विज साधुभिर्ग्रस्तहृदयो भक्तैर्भक्तजनप्रियः नाहमात्मानमाशासे मद्भक्तैः साधुभिर्विना श्रियं चात्यन्तिकीं ब्रह्मन् येषां गतिरहं परा ये दारागारपुत्राप्तान् प्राणान् वित्तमिमं परं हित्वा मां शरणं याताः कथं तां त्यक्तुमुत्सहे मयि निर्बद्धहृदयाः साधवः समदर्शनाः वशीकुर्वन्ति मां भक्त्या सत्स्त्रियः सत्पतिं यथा मत्सेवया प्रतीतं च सालोक्यादिचतुष्टयं नेच्छन्ति सेवया पूर्णा कुतोऽन्यत्कालविद्रुतं साधवो हृदयं मह्यं साधूनां हृदयं त्वहं मदन्यत्ते न जानन्ति नाहं तेभ्यो मनागपि उपायं कथयिष्यामि तव विप्रशृणुष्व तत् अयं ह्यात्मा विचारस्ते यतस्तं यातु वै भवान् साधु सुप्रहितं तेजः प्रहर्तुः कुरुते शिवं तपो विद्या च विप्राणां निःश्रेयसकरे उभे ते एव दुर्विनीतस्य कल्पेते कर्तुरन्यथा ब्रह्मन् तद्गच्छ भद्रं ते नाभागतनयं नृपं क्षमापय महाभागं ततः शान्तिर्भविष्यति। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे अम्बरीशचरिते चतुर्थोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओं नमो भगवते वासुदेवाय। अथ पंचमोऽध्यायः। श्रीशुक उवाच एवं भगवतादिष्टो दुर्वासाश्चक्रतापितः अम्बरीशमुपावृत्य तत्पादौ दुःखितो ग्रहीत। तस्य सोद्यमनं वीक्ष्य पादस्पर्शविलज्जितः अस्तावीत् तद्धरेरस्त्रं कृपया पीडितो भृशम्। अम्बरीश उवाच त्वमग्निर्भगवान् सूर्यस्त्वं सोमो ज्योतिषां पतिः त्वमापस्त्वं क्षितिर्व्योम वायुर्मात्रेन्द्रियाणि च। सुदर्शन नमस्तुभ्यं सहस्राराच्युतप्रिय सर्वास्त्रघातिन् विप्राय स्वस्ति भूया इडस्पते। त्वं धर्मस्त्वमृतं सत्यं त्वं यज्ञोऽखिलयज्ञभुक् त्वं लोकपालः सर्वात्मा त्वं तेजः पौरुषं परम्।
नमः सुनावाखिलधर्मसेतवे यधर्मशीलासुरधूमकेतवे त्रैलोक्यगोपाय विशुद्धवर्चसे मनोजवायाद्भुतकर्मणे गृणे त्वत्तेजसा धर्ममयेन संवृतं तमः प्रकाशश्च धृतो महात्मनां दुरत्ययस्ते महिमा गिरां पदे त्वद्रूपमेतत् सदसत्परावरम् यदा विसृष्टस्त्वमनञ्जनेन वै बलं प्रविष्टो जितदैत्यदानवम् बाहूदरोर्वङ्घ्रिशिरोधराणि वृक्णन्नजस्रं प्रधने विराजसे सत्वं जगत्त्राणखलप्रहाणये निरूपितः सर्वसहो गदाभृता विप्रस्य चास्मत्कुलदैवहेतवे विधेहि भद्रं तदनुग्रहो हि नः यद्यस्ति दत्तमिष्टं वा स्वधर्मो वा स्वनुष्ठितः कुलं नो विप्रदैवं चेद्विजो भवतु विज्वरः यदि नो भगवान् प्रीत एकः सर्वगुणाश्रयः सर्वभूतात्मभावेन द्विजो भवतु विज्वरः। श्रीशुक उवाच इति संस्तुवतो राज्ञो विष्णुचक्रं सुदर्शनम् असाम्यत् सर्वतो विप्रं प्रदहत राजयाचयया समुक्तोऽस्त्राग्नितापेन दुर्वासाः स्वस्तिमांस्ततः प्रशंसतमुर्वीशं युञ्जानः परमाशिषः। दुर्वास उवाच अहो अनन्तदासानां महत्त्वं दृष्टमद्य मे कृतागसोऽपि यद्राजन्मङ्गलानि समीहसे दुष्करः को नु साधूनां दुस्त्यजो वा महात्मनां यैः सङ्गृहीतो भगवान् सात्वतां ऋषभो हरिः यन्नाम श्रुतिमात्रेण पुमान् भवति निर्मलः तस्य तीर्थपदः किं वा दासानाम् अवशिष्यते राजन् अनुगृहीतोऽहं त्वयाति करुणात्मना मदघं पृष्ठतः कृत्वा प्राणायन्मेभिरक्षिताः राजा तम् अकृताहारः प्रत्यागमनकाङ्क्षया चरणाबुपसङ्गृह्य प्रसाद्य समभोजयत् शोषित्वा धृतमानीतम् आतिथ्यं सार्वकामिकं तृप्तात्मा नृपतिं प्राह भुज्यतामिति सादरं प्रीतोऽस्म्यनुगृहीतोऽस्मि तव भागवतस्य वै दर्शनस्पर्शनालापैरातिथ्येनात्ममेधसा कर्मावदात मे तत्ते गायन्ति स्वस्त्रियो मुहुः कीर्तिं परमपुण्यां च कीर्तयिष्यति भूरियम्। श्रीशुक उवाच एवं संकीर्त्य राजानं दुर्वासः परितोषितः ययो विहाय सा मन्त्र्य ब्रह्मलोकमहैतुकं संवत्सरोत्यगात्तावत् यावता नागतो गतः मुनिस्तद्दर्शनाकाङ्क्षो राजाभक्षो बभूवः गते च दुर्वाससि सोऽम्बरीशो द्विजोपयोगातिपवित्रमाहरत् ऋषेर्विमोक्षं व्यसनं च बुद्ध्वा मेने स्ववीर्यं च परानुभावम् एवं विधानेकगुणः स राजा परात्मनि ब्रह्मणि वासुदेवे क्रियाकलापैः समुवाह भक्तिं यया विरिञ्च्यान्निरयांश्चकार अथाम्बरीशस्तनयेषु राज्यं समानशीलेषु विसृज्य धीरः वनं विवेशात्मनि वासुदेवे मनो ददध्वस्तगुणप्रवाहः इत्येतत् पुण्यमाख्यानम् अम्बरीशस्य भूपतेः संकीर्तयन् अनुध्यायन् भक्तो भगवतो भवेत्। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे अम्बरीशचरितं नाम पंचमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय।
अथ षष्ठोऽध्यायः। श्रीशुक उवाच विरूपः केतुमान् शम्भुः अम्बरीषसुतास्त्रयः विरूपात् पृषदस्वभूत् तत्पुत्रस्तु रथितरः। रथितरस्य प्रजस्य भार्यायां तन्तवेर्थितः अंगिरा जनयामास ब्रह्मवर्चस्विनः सुतान्। एते क्षेत्रे प्रसूता वै पुनस्त्वाङ्गिरसा स्मृताः। रथितराणां प्रवरा क्षत्रोपेता द्विजातयः क्षुवतस्तु मनोर्जज्ञे इक्ष्वाकुर्घ्राणतः सुतः। तस्य पुत्रशतज्येष्ठा विकुक्षी निमिदण्डकाः तेषां पुरस्तात् अववन् आर्यावर्ते नृपा नृप। 25 पश्चाच्च त्रयो मध्ये परेण्यतः स एकदाष्टका श्राद्धे इक्ष्वाकुः मांसमानीयतां मेध्यं विकुक्षे गच्छमाचिरं। तथेति सवनं गत्वा मृगान् हत्वा क्रियार्हणान् श्रान्तो बुभुक्षितो वीरः सशंसादतपस्मृतिः। शेषं निवेदयामास पित्रे तेन च तद्गुरुः चोदितः प्रोक्षणायाः दुष्टमेतद् अकर्मकं। ज्ञात्वा पुत्रस्य तत्कर्म गुरुणा विहितं नृपः देशान्निस्सारयामास सुतं त्यक्तविधिं वृषा। स तु विप्रेण संवादं जापकेन समाचरन् त्यक्त्वा कलेवरं योगी स तेनावापयत् परं। पितर्युपरते भेत्य विकुक्षी पृथिवीमिमां सासदीजे हरिं यज्ञैः ससाद इति विश्रुतः। पुरञ्जयस्तस्य सुत इन्द्रवाह इति ऋतः ककुत्स्थ इति चाप्युक्तः शृणु नामानि कर्मभिः। कृतान्त आसीत् समरो देवानां सह दानवैः पार्ष्णिग्राहो वृतो वीरो देवैर्दैत्यपराजितैः। वचनाद्देवदेवस्य विष्णुर्विश्वात्मनः प्रभोः वाहनत्वे वृतस्तस्य बभूवेन्द्रो महावृषः। ससन्नद्धो धनुर्दिव्यम् आदाय विशिखान् सितान् स्तूयमानः समारुह्य युयुत्सुः ककुदि स्थितः। तेजसाप्यायितो विष्णोः पुरुषस्य परात्मनः प्रतीच्यां दिशि दैत्यानां निरुणत्रिदशैः पुरम्। तैस्तस्य चाभूत् प्रधनं तुमुलं लोमहर्षणं यमाय भल्लैरनयद्दैत्यान् एभिययुर्मृधे। तस्येषु पाता विमुखं युगान्ताग्निमिवोल्बणं विसृज्य दुद्रुवुर्दैत्या हन्यमानः स्वमालयं। जित्वा पुरं धनं सर्वं सश्रीकं वज्रपाणये प्रत्ययच्छत्सराजर्षिरिति नामभिराहृतः। पुरञ्जयस्य पुत्रो भूत् अनेनास्तत्सुतः पृथुः विश्वरन्धिस्ततश्चन्द्रो युवनाश्वश्च तत्सुतः। सावस्तस्तत्सुतो येन सावस्ती निर्ममे पुरी बृहदश्वस्तु सावस्तिस्ततः कुवलयाश्वकः। यः प्रियार्थमुतङ्कस्य धुन्धुनामासुरं बली सुतानामेकविंशत्या सहस्रैरहनद्वृतः। धुन्धुमार इति ख्यातस्तत्सुतास्ते च जज्वलुः धुन्धोर्मुखाग्निना सर्वे त्रय एवावशेषिताः। दृढाश्व कपिलाश्वश्च भद्राश्व इति भारत दृढाश्वपुत्रो हर्यश्वो निकुम्भस्तत्सुतः स्मृतः। बर्हणाश्वो निकुम्भस्य कृशाश्वोथास्यसेनजित् युवनाश्वो भवत्तस्य सोनपत्यो वनं गतः। भार्या सतेन निर्विण्ण ऋषयोस्य कृपालवः इष्टिं स्म वर्तयाञ्चक्रुरैन्द्रिं तेषु समाहिताः। राजा तद्यज्ञसदनं प्रविष्टो निशितर्षितः दृष्ट्वा शयानान् विप्रांस्तान् पपौ मन्त्रजलं स्वयम्। उत्थितास्ते निशाम्याथ विदकं कलशं प्रभो पप्रच्छु कस्य कर्मेदं पीतं पुंसवनं जलम्। राज्ञा पीतं विदित्वाथ ईश्वरप्रहितेन ते ईश्वराय नमश्चक्रुः अहो दैवबलं बलं। ततः कालौपावृत्ते कुक्षिं निर्विद्य दक्षिणं युवनाश्वस्य तनयश्चक्रवर्ती जजानः। कं धास्यति कुमारोऽयं स्तन्यं रोरूयते भृशं मां धाता वत्समारोदीरितीन्द्रो देशिनीमदात्। नममार पिता तस्य विप्रदेव प्रसादतः युवनाश्वोऽथ तत्रैव तपसा सिद्धिमन्वगात्। त्रसद्दस्युरितीन्द्रोऽङ्ग विदधे नाम तस्य वै यस्मात् त्रसन्ति ह्युद्विग्नादस्यवो रावणादयः। यौवनाश्वोऽथ मान्धाता चक्रवर्त्यवनीं प्रभुः सप्तद्वीपवतीमेकः ससासाच्युत तेजसा। ईजे च यज्ञं क्रतुभिरात्मविद् भूरि दक्षिणैः सर्वदेवमयं देवं सर्वात्मकमतीन्द्रियं। द्रव्यं मन्त्रो विधिर्यज्ञो यजमानस्तथार्त्विजः धर्मो देशश्च कालश्च सर्वमेतद् यदात्मकं। यावत् सूर्य उदेति स्म यावच्च प्रतितिष्ठति सर्वं तद्यौवनाश्वस्य मान्धातुः क्षेत्रमुच्यते। ससबिन्दोर्द्वैतरी बिन्दुमत्या मदान् नृपः
पुरुकुत्सम् अम्बरीशं मुचुकुन्दं च योगिनं तेषां सुसारः 50 सौभरीं बभ्रिरे पतिं यमुनान्तर्जले मग्नस्तप्यमानः परन्तपः निर्वृतिं मीनराजस्य वीक्ष्य मैथुनधर्मिणः जातस्प्रियो नृपं विप्रः कन्यामेकामयाचत सुप्याः गृह्यतां ब्रह्मन् कामं कन्या स्वयंवरे स विचिन्त्य प्रियं स्त्रीणां जरठो यमसम्मतः बलीपलितये जत्क इत्यहं प्रत्युदाहृतः साधयिष्ये तथात्मानं सुरस्त्रीणामपीप्सितं किं पुनर्मनुजेन्द्राणाम् इति व्यवसितः प्रभुः मुनिः प्रवेशितः क्षत्राकन्यान्तः पुरमृद्धिमद् वृतश्च राजकन्याभिरेकः 50 तासां कलिरभूत् भूयान् तदर्थे पुह्यसौहृदं ममानुरूपो नायम्ब इति तद्गतचेतसां स बहुवृचस्ताभिरपारणीय तपः श्रियानर्घ्यपरिच्छदेषु गृहेषु नानोपवनामलाम्भः सरस्सु सौगन्धिककाननेषु महार्हशय्यासनवस्त्रभूषणस्नानानुलेपाभ्यवहारमाल्यकैः स्वलङ्कृतस्त्रीपुरुषेषु नित्यदारे मेनुगायद्विजभृङ्गबन्दिषु यद्गार्हस्थ्यं तु संवीक्ष्य सप्तद्वीपवती पतिः विस्मितस्तम्भमजहात् सार्वभौमश्रियान्वितम् एवं गृहेष्वविरतो विषयान् विविधैः सुखैः सेवमानो न चातुष्यद् आज्यस्तोकैरिवानलः स कदाचित् उपासीन आत्मा पह्नवमात्मनः ददर्श बहुरिचाचार्यो मीनसङ्गसमुत्थितम् अहो इमं पश्यत मे विनाशं तपस्विनः सच्चरितव्रतस्य अन्तर्जले वारिचर प्रसङ्गात् प्रच्यावितं ब्रह्मचिरं धृतं यत् सङ्गं त्यजेत मिथुनव्रतिनां मुमुक्षुः सर्वात्मना न विसृजेत् बहिरिन्द्रियाणि एकश्चरन् रहसि चित्तमनन्तईशे युञ्जीत तद्व्रतिषु साधुषु चेत् प्रसङ्गः एकस्तपस्भ्यः मथाम्बसि मत्स्यसङ्गात् 50 पञ्चसहस्रसर्गः नान्तं व्रजाम्युभयकृत्य मनोरथानां मायागुणैर्ऋतमतिर्विषयेऽर्थभावः एवं वसन् गृहे कालं विरक्तो न्यासमास्थितः वनं जगामानुययुस्तत्पत्न्यः पतिदेवताः तत्र तप्त्वा तपस्तीक्ष्णम् आत्मकर्षणमात्मवान् सहैवाग्निभिरात्मानं युयोज परमात्मनि तास्वपत्युर्महाराज निरीक्ष्याध्यात्मिकीं गतिम् अन्वीयुस्तत्प्रभावेण अग्निं शान्तमिवार्चिसः हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सौभर्याख्याने षष्ठोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओं नमो भगवते वासुदेवाय। अथ सप्तमोऽध्यायः। श्रीशुक उवाच मान्धातुः पुत्रप्रवरो योऽम्बरीशः प्रकीर्तितः पितामहेन प्रवृत्तो यौवनाश्वश्च तत्सुतः आरीतस्तस्य पुत्रो भून्मान्धातृप्रवरा इमे नर्मदा भ्रातृभिर्दत्ता पुरुकुत्साय योरगैः तया रसातलं नीतो भुजगेन्द्रप्रयुक्तया गन्धर्वान् अवदित् तत्र बध्यान् वै विष्णुशक्तिधृक् नागाल्लब्धवरः सर्पात् अभयं स्मरतामिदं त्रसद्दस्युपौरुकुत्सो यो नरण्यस्य देहकृत् हर्यश्वस्तत्सुतस्तस्मात् अरुणोऽथ त्रिबन्धनः तस्य सत्यव्रतः पुत्रस्त्रिशङ्कुरिति विश्रुतः
प्राप्तश्चाण्डालतां शापात् गुरोः कौशिकतेजसा सशरीरो गतः स्वर्गम् अद्यापि दिवि दृश्यते पातितो वाक्शिरा देवैस्तेनैव स्तम्भितो बलात् त्रैशङ्कवो हरिश्चन्द्रो विश्वामित्रवसिष्ठयोः यन्निमित्तमभूत् युद्धं पक्षिणोर्बहुवार्षिकं सोनपत्यो विषण्णात्मा नारदस्योपदेशतः वरुणं शरणं यातः पुत्रो मे जायतां प्रभो यदि वीरो महाराज तेनैव त्वां यजे इति तथेति वरुणेनास्य पुत्रो जातस्तु रोहितः जातः सुतो यनेनाङ्ग मां यजस्वेति सोऽब्रवीत् यदा पशुर्निर्दशः स्यात् अथ मेध्यो भवेदिति निर्दशे च स आगत्य यजस्वेत्याह सोऽब्रवीत् दन्ता पशुर्यज्जायेरन् अथ मेध्यो भवेदिति जाता दन्ता यजस्वेति स प्रत्याहाथ सोऽब्रवीत् यदा पतन्त्यस्य दन्ता अथ मेध्यो भवेदिति पशोर्निपतिता दन्ता यजस्वेत्याह सोऽब्रवीत् यदा पशुः पुनर्दन्ता जायन्तेऽथ पशुः शुचिः पुनर्जाता यजस्वेति स प्रत्याहाथ सोऽब्रवीत् सान्नाहिको यदा राजन्योऽथ पशुः शुचिः इति पुत्रानुरागेण स्नेहयन्त्रितचेतसा कालं वञ्चयता तम् उक्तो देवस्तमैक्षत रोहितस्तदभिज्ञाय पितुः कर्म चिकीर्षितं प्राणप्रेप्सुर्धनुष्पाणिः अरण्यं प्रत्यपद्यत पितरं वरुणग्रस्तं श्रुत्वा जातमहोदरं रोहितो ग्राममेयाय तमिन्द्रः प्रत्यसेदत भूमेः पर्यटनं पुण्यं तीर्थक्षेत्रनिसेवनैः रोहितायादिशच्चक्र सोऽप्यरण्ये वसत्समाम् एवं द्वितीये तृतीये चतुर्थे पञ्चमे तथा अव्येत्यावेत्यस्थविरो विप्रो भूत्वा वृत्रः षष्ठं संवत्सरं तत्र चरित्वा रोहितः पुरीम् उपव्रजन् अजीगर्तात् अक्रीणान् मध्यमं सुतं सुनश्चेपं पशुं पित्रे प्रदाय समवन्दत ततः पुरुषमेधेन हरिश्चन्द्रो महायशाः मुक्तोदरो यजद्देवान् वरुणादीन् महत्कथः विश्वामित्रो भवत्तस्मिन् होता चाध्वर्युरात्मवान् जमदग्निरभूत् ब्रह्मा वसिष्ठो यास्य सामगः तस्मै तुष्टो ददाविन्द्रः सातकौम्बमयं रथं सुनश्चेपस्य माहात्म्यम् उपरिष्टात् प्रचक्षते सत्यसारां धृतिं दृष्ट्वा सवार्यस्य च भूपतेः विश्वामित्रो वृषं प्रीतो ददावविहतां गतिं मनः पृथिव्यां तामद्भिस्तेजसापो निलेन तत् खेवायुं धारयन् तच्च भूतादौ तं महात्मनि तस्मिन् ज्ञानकलां ध्यात्वा तया ज्ञानं विनिर्दहन् हित्वा तां स्वेन भावेन निर्वाणसुखसंविदा अनिर्देश्याप्रतर्क्येण तस्थो विध्वस्तबन्धनः हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे हरिश्चन्द्रोपाख्यानं नाम सप्तमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। जय श्रीमन्नारायण।